नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुश्चिवतनाशिवं भूपते नमः शिवासरव्यायातमतया नो रुद्रमयः याते रुद्रशिवातनो रघोरा पापकाशिनीः तया हस्तनवः सन्तमया गिरिसन्तापिताकशीः यामिषं गिरिशन्तः हस्ते बिभर्षस्तमे शिवाङ्गिरिकृतां कुरु माहि पुंसे पुरुषं जगत् शिवेन वचसा त्वाग्रिसाच्च वदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असतो अद्यमोदति वक्ता कृतमो दैव्याभिषको अहीगुश्च सर्वः अव्यं भयं सर्वः आस्ययातु धान्यः असव्यस्ताम्रो आरो नवोतरभ्रस्वमङ्गलः ये ते मातुं रुद्रा अभितो दक्षश्रिताः सहस्रशोडैषाम् हेन जीमहे असंज्ञावसत्पतिनीरग्रीवो विलोहितः उतैनं गोपा अधुसन्नतु सन्नुरहर्यः उतैनं विश्वाभूतानि सदृशोमयातनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्मानोऽहं तेभ्यो करं नमः धर्मस्तु भयोदाप्तियोग्यं यास्य ते हस्ते शभपरता भगवपः अवतच्च धनस्त्वं सहस्राक्षस्वते च्युते निशीर्यशल्यानः मुखासिवानः सुमना भवः विद्यन्तनः कपर्दिनो विसर्यो बाणभागं वतः अनः सन्न्यस्ते सभाभुरुषणशङ्करिः याते हेतर्मे दुष्टमहस्ते बभूवते नमः तयास्मान् विश्वतोस्तमयक्मयः परिभुजः नमस्ते अस्वायुधाय अनाथताय दुष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते जन्मनो हेतिरस्मान् वृणक्त विश्वतः अतो यक्षतिस्तवारे अस्मन्निदेहितो